तस्मान्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनेये नमः। वाक्यकारं मुररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। मुनित्रयं नमस्कृत्य तदुक्तेः परिभावे च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रोत्रारन्ते च नैर्गुण्यैर्महर्षिविरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तराम्। अग्रे तृतीयाध्याये कृत्प्रत्ययाः तिङ्प्रत्ययाश्च विहिताः सन्ति। कृत्प्रत्ययेषु अस्माभिः कृत्यप्रत्ययाः दृष्टाः एवं कृत्प्रत्ययाः अपि केचन दृष्टाः सन्ति। एतावत्पर्यन्तं तृतीयाध्यायस्य प्रथमपादस्य अध्ययनं समाप्तं। कुतः एतदुच्यते इत्युक्ते कृत्प्रत्ययाः अष्टाध्याय्यां कृत्सूत्राणि यथा सन्ति तथैव अधिकतया सिद्धान्तकौमुद्यां कृत्प्रकरणे पठितानि सन्ति। अतः इदानीं तत्क्रमेण अस्माभिः गम्यमानमस्ति। अतः तत्र अन्ते इति तृतीयाध्यायस्य प्रथमपादः इति लिखितम्। इदानीं तृतीयाध्यायस्य द्वितीयपादे आदिमं सूत्रमस्ति कर्मण्यण इति। कर्मणि अण् इति पदच्छेदः। द्विपदं सूत्रं। कर्मणि इति कर्मन् इति शब्दस्य सप्तमी विभक्ति एकवचनम्, अण् इति प्रथमा विभक्ति एकवचनं विधीयमानम्। कर्मणि इति सप्तमे श्रवणात् तत्रोपपदं सप्तमे स्थम् इति परिभाषायाः उपस्थितिः भवति। कर्मण्यण इत्यादौ अस्मिन् धात्वधिकारे कर्मण्यण इत्यादौ सप्तम्यन्तेन स्थितं यत्पदं तद्वाच्यं यत् तस्य उपपदमिति संज्ञा भवति इति। कर्मणि इति सप्तम्यन्तमस्ति, तद्वाचकं पदं कर्मण्यण इति सूत्रे उदाहरणं भवति कुम्भकारः इति। कुम्भ इति भवति। कुम्भ इत्यस्य उपपदसंज्ञा अग्रे पश्यामः। कर्मण्युपपदे धातुः अण् स्यात्। कुम्भं करोति इति लौकिकविग्रहवाक्यं कुम्भ नस् कृ इति अलौकिकविग्रहवाक्यम्। अत्र उपपदमतिङ् इति सूत्रेण समासः। उपपदं सुबन्तं समर्थेन सह समस्यते। पूर्वपदं सुबन्तं उत्तरं तु तिङन्तं न। धातुः धातुः अपि न, कृत्प्रत्ययान्तः शब्दः सुबन्तं न। उपपदमतिङ् उपपदं सुबन्तं कुम्भाङ्गस् इति उपपदं सुबन्तं समर्थेन सह समस्यते। कार इति इत्यनेन समस्यते। उपपदमतिङ् इत्यनेन समासः सुपोधातुप्रातिपदिकयोः इत्यनेन सुब्लुक्। लौकिकविग्रहवाक्यं कुम्भं करोति इति वक्तव्यम्। अलौकिकविग्रहवाक्यं तु कुम्भाङ्गस्कार इति। तत्र कर्तृकर्मणोः कृति इति एकं सूत्रं न कुम्भ तदेव उच्यते। कुम्भं करोति इति लौकिकविग्रहवाक्यम्। अलौकिकविग्रहवाक्यं तु कुम्भ नस् कृ अण् इति अलौकिकविग्रहवाक्यं। कुतः कृ अण् अयं कृदन्तः कृत्प्रत्ययान्तः। अतः एकं सूत्रमस्ति कर्तृकर्मणोः कृति इति। कृद्योगे कर्तृकर्मणि षष्ठी स्यात्। यद्यपि द्वितीया प्राप्नोति, कर्तुरीप्सिततमं कर्म कर्मसंज्ञैव प्राप्नोति, किन्तु तद् अपवादतया इदमारब्धं कर्तृकर्मणोः कृति इति। कृद्योगे कर्तृकर्मणि च षष्ठी स्यात्। कृद्योगः अस्ति, अत्र कृ धातुः सकर्मकः, अतः कर्तरि प्रत्ययः, कर्ता उक्तः, कर्म अनुक्तम्, अनुक्ते कर्मणि द्वितीया, तदपवादतया कृद्योगे षष्ठी, कर्तरि षष्ठी एष, कर्मणि षष्ठी एष। अवगतं? कृ कुम्भ नस् कृ अण् अण् नकारस्य हलन्त्यम् अ अयं नित्, अतः अचोन्यणिति निति निति च प्रत्ययपरे अजन्तस्याङ्गस्य वृद्धिः स्यात् इत्यनेन वृद्धिः भवति। कुम्भ नस् कार। उपपदमतिङ् इत्यनेन समासः सुपोधातुप्रातिपदिकयोः इत्यनेन सुपः लुक्। कुम्भकार इति जातम्। कृत्प्रत्ययान्तः अयम्, अतः कृत्तद्धितसमासाश्च इत्यनेन प्रातिपदिकसंज्ञायां विशिष्टात्
प्रथमा विभक्ति एकवचन विवक्षायां पुल्लिंगे सुप्रत्यये कुंभकार ऋत्व विसर्गे कुंभकारः इति। कर्मण्यण कर्मण्योपपदे धातोः अण्ण स्यात् उपपदसमासः कुंभं करोति इति कुंभकारः। आदित्यं पश्यति इत्यादौ अनभिधानात् नाणम्। यथा इदानीं कुंभं करोति इति वर्तते तद्वत् आदित्यं पश्यति इति कश्चन प्रयोगः। दृशिर् इति धातुः पश्यति इति भवति। यथा कुम्भाङ्गस् कृ अण तद्वत् इदानीम् आदित्याङ्गस् दृश् अण भवतु इति चेत् अत्र अनभिधानात् अण् प्रत्ययः न भवति। अनभिधानम् इत्युक्ते एतादृशविषयेषु ऋषीणां प्रयोगः न दृश्यते। त्रयाणां मुनीनाम् अनुग्रहः नास्ति, तदेव अनभिधानम्। आदित्यं पश्यति इत्यादौ अनभिधानात् न इति भाष्ये उक्तम्। शीलिकामि भक्ष्याचा आचरिभ्यो नः इति एकं वार्तिकम्। कः अर्थः? शीली नाम शीलसमाधौ इति धातुः इकानिर्देशः। शीली कामि कमुकान्तौ इति धातुः इकानिर्देशः। भक्षि भक्ष भक्षणे इति धातुः इकानिर्देशः। एवं आङ्पूर्वक चर धातु आचरि शीलिश्च कामिश्च भक्षिश्च आचरिश्च एतेषाम् इतरेत्रयोगद्वन्द्वः शीलिकामि भक्ष्याच आचरयः तेभ्यः आचरिभ्यः एभ्यः न स्यात्। एभ्यः धातुभ्यः कर्मण्युपपदे एतेभ्यः धातुभ्यः न स्यात्। कर्मण्यण इति सूत्रेण तु कर्मण्युपपदे सर्वेभ्यः धातुभ्यः अण् प्रत्ययः प्राप्तः। इदानीं संकोचः क्रियते वार्तिककारैः। एते कर्मण्युपपदे एतेभ्यः धातुभ्यः न इति प्रत्ययः भवति। अण् न एतयोः भेदः कः? अण् चेत् टिड्ढाणै स्त्रीलिङ्गे ङि प्रत्ययः भवति। न चेत् न भवति। न चेदपि ङीप् प्रत्ययः भवति। तत्तु ताच्छीलिके यः न विहितः तस्य न प्रत्ययान्तस्य स्त्रीत्वविवक्षायां ङीप् भवति। छात्री इति उदाहरणं तत्र स्त्रीप्रत्ययप्रकरणे दृष्टम्। भवतु इदानीं किं जातं? शीलिकामि भक्ष्याचरिभ्यो नः अणो अपवादः। कर्मण्यण इति सूत्रेण अण् प्रत्ययः प्राप्तः। तदपवादतया इदं वार्तिकं पठितम्। मांसशीली इति वा? मांसशीला मांसं शीलयति। मांसशीला मांसं स्वभावतया खादितुम् इच्छति यास मांसशीला। मांस इति कर्म उपपदे मांस नस् शील धातोः न प्रत्ययः शीला मांसशीला सुपो धातु प्रातिपदिकयोः उपपदमति मांसशीला। अतएव स्त्रीलिङ्गे दीक्षितैः दत्तम् उदाहरणं मांसशीला। अण् चेत् मांसशीली इति स्यात्, तन्मा भवतु। अण् न एतयोः भेदः अयमेव। मांसशीला मांसकामा मांसं कामयते मांसकामा। मांसभक्षा मांसं भक्षयति मांसभक्षा। मांसाचारा मांसं आचरत् कल्याणाचारा कल्याणम् आचरति कल्याणाचारा। कल्याणं नाम शुभम् इत्यर्थः। शुभम् आचरति इति कल्याणाचारा। शीलिकामि भक्ष्याचरिभ्यो नः।
अणोपवादार्थः नः मांसशीला मांसकाम मांसभक्षा कल्याणाचारा ईक्षिभक्षिभ्यां च इति अपरं वार्तिकम् ईक्षिभक्षिभ्यां च ईक्षि ईक्ष दर्शने भक्ष धातुः वर्तते ईक्षिक्षमिभ्यां च इति वार्तिकम् ईक्षदर्शने इति धातुः एवं क्षम उपशमे इति मन्ये धातुः एताभ्यां द्वाभ्यां धातुभ्यां परे अण् अपवादतया न इति प्रत्ययः भवति कर्मण्युपपदे कर्मण्युपपदे एताभ्याम् अणपवादतया न स्यात् सुखप्रतीक्षा सुखं प्रतीक्षते सर्वोऽपि प्राणिविशेषः सुखं प्रतीक्षते सुख नस् प्रतीति उपसर्गपूर्वक ईक्ष धातुः न प्रत्ययः सवर्णदीर्घः सुख नस् प्रतीक्ष अ उपपदमतिं सुपो धातु प्रातिपदिकयोः इत्यनेन सुपः लुक् प्रतीक्ष प्रतीक्षा स्त्रीलिङ्गे प्रतीक्षा सुख प्रतीक्षा इति एवमेव बहुक्षमा बहुं क्षमते बहुं क्षमते इति लौकिकविग्रहवाक्यं बहु नस् क्षम न उपपदमतिं सुपोधातु प्रातिपदिकयोः बहुक्षमा स्त्रीलिङ्गे अजाद्यतष्टा बहुक्षमा बहुक्षमः इति पुल्लिङ्गे किमर्थं बहुक्षमा इति स्त्रीलिङ्गे दत्तमिति चेत् अत्र न अण् नास्ति अतः टिड्ढाणे इत्यनेन ङीप् प्रत्ययः न भवति इति द्योतनाय दीक्षितैः तादृशम् उदाहरणम् अन्विष्टं दत्तं च ईक्षिक्षमिभ्यां च सुखप्रतीक्षा बहुक्षमा कथं तर्हि गंगाधर भूधरादयः कर्मण्युपपदे धातुः अण् इति कथयन्ति अण् प्रत्ययः भवति चेत् अजन्तधातुः चेत् वृद्धिः भवति अजन्तस्य उपदायाम् अकारः अस्ति चेत् किं भवति अत उपदायाः इत्यनेन वृद्धिः भवति इदानीं तादृशं किञ्चित् उदाहरणमस्ति गंगाधरः इति गंगायाः धरः पूर्वपक्षे गंगायाः धरः अथवा गंगां धारयति अथवा गंगां धरति इति विग्रहे गंगा इति उपपदे धृ धातोः कर्मण्येन इत्यनेन अणि धार इति भवति गंगाधारः इति वक्तव्यं गंगाधरः इति कथम् एवं भूधरः भुवं धरति भूधारः इति वक्तव्यं कथं भूधरः इति प्रश्नः अवगतं कथं तर्हि गंगाधर भूधरादयः अत्र उच्यते धरतीति धरः धरतीति धरः किं जातम् अच प्रत्ययान्तः अयं शब्दः धृ आ धर आ धरः आदौ धरः इति रूपं साधनीयं गंगायाः धरः इति शेषषष्ट्यन्तेन समासः कर्मणि षष्ठी न शेषषष्ठी नाम कर्तृकर्मणोः कृति इति सूत्रेण यत्र षष्ठी विधीयते सा कर्मणि षष्ठी कर्तरि षष्ठी वा षष्ठी शेषे इति सूत्रेण यत्र षष्ठी विधीयते सा शेषषष्ठी इति कथ्यते अवगतं प्रकृते पश्यतु धरति इति धरः गंगायाः धरः गंगाधरः गंगां धरति इति नार्थ न विग्रहवाक्यमत्र धरति इति धरः गंगायाः धरः गंगाधरः एवमेव धरति इति धरः गंगायाः भुवं भुवः धरः भूधरः
इति एतादृशम् उदाहरणं संस्कृतवाङ्मये बहु अस्ति। अतः एतत् न विस्मर्तव्यं। काव्यादि अध्ययने तु एतादृशानाम् उदाहरणानि बहूनि दृश्यन्ते। अत्र गंगा नस् ध्रु अण् एवं नार्थः, एवं विग्रहवाक्यं। कथं तर्हि गंगाधर भूधरादयः कर्मणः शेषत्वविवक्षायां भविष्यन्ति। ह्वावामश्च ह्वावामः च द्विपदं सूत्रम्। ह्वावामः पंचमी विभक्ति एकवचनं, च इति अव्ययम्। कर्मण्यण इति सूत्रम् अनुवर्तते, कर्मणि इति अण् इति च। अत्र ह्वावामः इत्यत्र ह्वाश्च वाश्च मुच नाम वाश्च वाश्च माश्च एतेषां समाहारद्वन्द्वः। पंचमी विभक्ति एकवचनं ह्वावामः। ज्ञायते? ह्वावामः नाम ह्वे स्पर्धायाम् इति धातुः, वे तन्तुसन्ताने इति धातुः, मां माने इति धातुः। एतेभ्यः कर्मण्युपपदे धातोः एतेभ्यः धातुभ्यः अण् प्रत्ययः भवति। ह्वावामश्च एभ्यः अण् स्यात्। का अपवादः? अग्रे स्वर्गह्वायः। स्वर्गं ह्वे स्पर्धायां स्वर्गं ह्वयति इति वा? स्वर्गम् अभिभवितुं वाञ्छति। स्वर्गं ह्वयति इति विग्रहे स्वर्ग इति उपपदे ह्वे स्पर्धायाम् इति धातोः क प्रत्ययः प्राप्तः। आतूनुपसर्गे कः इति अग्रे अस्ति। आदन्तात् धातोः अनुपसर्गे उपपदे कस्यात् इति तस्य सूत्रस्य अर्थः। प्रकृतेपि आदन्तः धातुः अस्ति, उपसर्गः उपपदे नास्ति, अतः क प्रत्ययः प्राप्तः। क प्रत्यये प्राप्ते तद् अपवादतया ह्वावामश्च इति सूत्रेण अण् प्रत्ययः। यद्यपि आदौ कर्मण्यण् इत्यनेन सामान्यतया अण् प्रत्ययः प्राप्तः, तद् बाधते आतोनुपसर्गे कः इत्यनेन क प्रत्ययः, तद् तस्यापि बाधः भवतु इत्येतदर्थं ह्वावामश्च इति सूत्रम् आरब्धम्। अत एव तत्र कापवादः इति उक्तम्। स्वर्ग ह्वा अण्, स्वर्ग ह्वा अ। इदानीम् अयम् अजादिप्रत्ययः आतो लोप इति च। अजाद् स्वर्ग ह्वायः इत्यस्ति खलु, आतो लोप इति चेत् न भवति। कुतः? अजाद्योः किदिटोः प्रयोः आतो लोपः स्यात् इति उक्तम्। अयम् अण् प्रत्ययः न कित् नापि नित्, अयं नित् खलु। अजाद्योः किदिटोः प्रयोः कित् नास्ति, अतः आलोपः न भवति। अतः आतो युक्षिण् कृतोः इत्यनेन युगागमः भवति। स्वर्ग नस् ह्वाय् अ उपपदमतिं सुपो धातु प्रातिपदिकयोः स्वर्ग ह्वायः इति। एवं तन्तुवायः तन्तुं वयते अथवा वयति। ह्वे तन्तुसन्ताने तन्तुं वयति इति तन्तुवायः। ज्ञायते? तन्तुं वयति यः सः तन्तुवायः इति कथ्यते। तन्तु नस् वे वे अण्। इदानीम् आदे च उपदेशे अशिति, उपदेशे एजन्तस्य धातुः आत्वं स्यात् न तु शिति इति आत्वं। पूर्वमपि तथैव ह्वे धातुः अपि तन्तु नस् वा अ आतो युक्षिण् कृतोः इत्यनेन युगागमः। तन्तु नस् वाय् अ सुपो धातु प्रातिपदिकयोः तन्तुवाय तन्तुवायः।
सूत्रेपि ह्वावामश्च इत्यत्र एजन्तानाम् एजन्तयोः एतयोः द्वयोः कृतात्वेन निर्देशः कृतः ह्वावा इति। अत्र तु आदेश उपदेशे अशीति इत्यनेन आत्मा। ततः माङ् मानयति धातुः धान्यमायः धान्यं मिनोति मिनोति इति धान्यमायः धान्यं किं तोलयति इत्यर्थः। यः सः सः धान्यमायः। वयम् आपणं गच्छामः, किलो द्वयं तण्डुलं स्वीकुर्मः, तत्र तण्डुलं यः तोलयति सः उच्यते धान्यमायः। यतोहि तण्डुलाः धान्येषु अन्तर्भवन्ति, गोधूमः धान्येषु अन्तर्भवन्ति। किं तन्तु धान्यमायः धान्य नस् मा अण् खलु उपपदमतिं सुपोधातु प्रातिपदिकयोः धान्य मा अण् धान्य मा आ आतो युक्तिं कृतो धान्यमाय आ धान्यमायः ज्ञायते। ह्वावामश्च एभ्यः अण् स्यात् कापवादः स्वर्गह्वायः तन्तुवायः धान्यमायः। आतोनुपसर्गे कः आतः अनुपसर्गे कः इति पदच्छेदः। त्रिपदं सूत्रम्। आतः तप्रकरणं कृतम्। आ इति आकारः विवक्षितः, तस्य तप्रकरणम् आत् इति, तस्य पंचमी विभक्ति एकवचनम् आतः। अनुपसर्गे आतः इति पंचमी विभक्ति एकवचनम्, अनुपसर्गे इति सप्तमी विभक्ति एकवचनं। न उपसर्गः अनुपसर्गः तस्मिन् अनुपसर्गे सप्तमी अस्ति इति कृत्वा तत्रोपपदं सप्तमी स्थम् इति परिभाषा अत्र उपतिष्ठते। कः प्रथमा विभक्ति एकवचनं विधीयमाने। अनुपसर्गे कर्मण्युपपदे कर्मण्यण इति अनुवर्तते। अनुपसर्गे कर्मण्युपपदे आदन्तात् धातुः आतः इति धातोः इत्यस्य विशेषणम्, अतः तदन्तविधिः। आदन्तात् धातोः कस्यात् गोदः गां ददाति इति विग्रहे गां यः ददाति सः उच्यते गोदः इति। गो नस् डुदाय् दाने इति धातोः आतोनुपसर्गे कः इत्यनेन क प्रत्ययः, यतोहि अयं धातुः आकारान्तः। गो नस् दा क लशक्वतद्धिते इति क प्रत्ययस्य इत्संज्ञा अ इति अवशिष्यते। गो नस् दा अ। इदानीं गो इति अनुपसर्गे उपपदमस्ति, कर्म उपपदमस्ति। उपपदमतिङ् इत्यनेन उपपदसमासः सुपोधातु प्रातिपदिकयोः इत्यनेन सुपः लुक्। गो दा अ। अत्र पश्यतु अ इति यः वर्तते सः कित् कु इत्यस्य सः कित् अजादिः अस्ति, अतः आतो लोप इति च अजाद्योः किदिटोः परयोः आतो लोपः स्यात् इत्यनेन आकारस्य लोपः। गो द अ गोदा कृदन्तत्वात् प्रातिपदिकसंज्ञायां सुबुत्पत्तो ऋत्वे विसर्गे च गोदः। एवमेव कम्बलदः कम्बलं ददाति इति कम्बलदः कम्बलनस् दा क कम्बलदः। कम्बलं धारयति अथवा कम्बलं धरति धरति न भवति, कम्बलं दधाति कम्बलधः भवति सः। कम्बलं ददाति कम्बलं धारयति इत्यस्मिन् अर्थे दुधाय् धारणपोषणयोः खलु कम्बलं किं दधाति इति सः कम्बलधः। आतोनुपसर्गे कः आदन्तात् धातोः कस् अनुपसर्गे अनुपसर्गात् कर्मण्युपपदे कस्यात् अण् अण् नाण् नाण् आतो लोपः गोदः कम्बलदः। पार्ष्णित्रं पार्ष्णि पार्ष्णिं पादमूलभागः पार्ष्णिति कथ्यते, तत् त्रायते त्रयं पालन इति धातुः अवगतं। पार्ष्णित्रं पार्ष्णिं त्रायते इति विग्रहे
पार्ष्णि इति उपपदे त्रेङ् पालने इति धातोः आतोनुपसर्गे कः इत्यनेन का प्रत्ययः पार्ष्णि ङस् त्रैङ् का त्रै का आदे च उपदेशे इति उपपदमते सुपो धातु प्रातिपदिकयोः पार्ष्णि त्रा का आतो लोप इति च पार्ष्णित्रम् अनुपसर्गे किम् आतोनुपसर्गे इत्यत्र अनुपसर्गे इति मास्तु आतः कः कर्मणि इति अनुवर्तते कर्मण्युपपदे आदन्तात् धातुः कस्यात् इदानीं गोसन्दायः गो गां संददाति गां सम्यक् ददाति इत्यस्मिन् अर्थे गो इति उपपदे समिति उपसर्गपूर्वक दा धातोः उपपदसमासे इदानीम् अत्रापि किं स्यात् आतः कः इति सूत्रेण कः प्रत्ययः स्यात् तन्मा भवतु इत्येतदर्थम् अनुपसर्गे इति उक्तम् अतः अनुपसर्गे इति उक्तत्वात् तत्र उपसर्गः अस्ति कर्म उपपदमस्ति अतः कर्म उपपदमस्ति गां सम्यक् ददाति इति खलु गो सं दा अतः अत्र क प्रत्ययः न भवति किन्तु अण् गो सं दा आतो युक्चिण् कृतोः इत्यनेन युगागमः गोसन्दाय गोसन्दायः अनुपसर्गे किं गोसन्दायः कविधौ सर्वत्र संप्रसारणिभ्यो दः डः कविधौ सर्वत्र संप्रसारणिभ्यो डः इति वार्तिकम् कविधौ सर्वत्र संप्रसारणिभ्यः नाम संप्रसारणम् अस्य अस्ति इति संप्रसारणि तेभ्यः संप्रसारणिभ्यः संप्रसारण अर्हेभ्यः धातुभ्यः यत्र क प्रत्ययः अपेक्षितः वर्तते तत्र क प्रत्ययः न भवति तत्र ड इति प्रत्ययः भवति इति वक्तव्यम् कविधौ क प्रत्यये कर्तव्ये सर्वत्र संप्रसारणार्हेभ्यः धातुभ्यः आदन्तेभ्यः किं भवति क न भवति तदपवादतया ड प्रत्ययः भवति ब्रह्म जिनाति ब्रह्मज्यः ज्यावयोहानौ इति धातुः ब्रह्म जिनाति इति विग्रहे ब्रह्मन् ङस् ज्या इदानीम् अनुपसर्गे कर्मणि उपपदे आदन्तात् धातोः कस्यात् इति क प्रत्ययः प्राप्नोति क प्रत्यये प्राप्ते तदपवादतया अयं संप्रसारणार्हः धातुः वर्तते यकारस्य इकारः संप्रसारणं विधीयते ग्रहिज्या वैव्यधि वष्टि विचति वृच्छति पृच्छति भृज्यतीनां इति च इति सूत्रेण तेन संप्रसारणे प्राप्ते तदपवादतया ड इति प्रत्ययः ब्रह्मन् ङस् ज्या ड उपपदमतिं सुपो धातु प्रातिपदिकयोः न लोपः प्रातिपदिकान्तस्य इति न लोपः ब्रह्म ज्या ड ड चुटु ब्रह्म ज्या अ इदानीं यद्यपि आ प्रत्ययः पूर्वस्य भसंज्ञा नास्ति भसंज्ञा यचिभम् इति सूत्रेण वक्तव्या यचिभम् इति सूत्रेण भसंज्ञा वक्तव्या चेत् सर्वनामस्थान भिन्नः प्रत्ययः स्यात् सः प्रत्ययः स्वौजस् इति आरभ्य उरः प्रवृत्तिभ्यः कप् इति मध्ये पठितः स्यात् अयं तु ड प्रत्ययः तत्र नास्ति ततः प्रागेव वर्तते अतः भसंज्ञा ज्या इत्यस्य नास्ति तर्हि डित्करणं किमर्थं डित् क्रियते चेत् टेः डितः बस्य टेर्लोपः स्यात् इति टेः इति एकं सूत्रमस्ति डित् भवति चेत् भसंज्ञकस्य टिलोपः भवति इदानीं टेः इति सूत्रस्य अत्र प्रसक्तिः नास्ति भसंज्ञा नास्ति खलु अतः डित् करणं व्यर्थं तद् व्यर्थीभूय किं ज्ञापयति अभस्यापि टेर्लोपः भवतु इति ज्ञापयति अतः प्रकृते भसंज्ञा नास्ति चेदपि ड किं सर्वत्र कविधौ संप्रसारणिभ्यो डः इति वार्तिके डित्करणसामर्थ्यात् अभस्यापि टेः लोपः भवति टेः इति सूत्रेण
किं जातं ब्रह्मज्य ब्रह्मज्य अवगतं ब्रह्म जिनाति इति ब्रह्मज्यः संप्रसारणं न भवति का भवति चेत् संप्रसारणं भवति संप्रसारणं मा भवतु इत्यर्थमेव अयं ड प्रत्ययः विहितः का प्रत्ययः भवति चेत् ज्या इति अस्ति खलु इदानीं ग्रहिज्या इत्यनेन संप्रसारणं यकारस्य इकारः संप्रसारणाच्च पूर्वरूपं किं जातं ज्या इत्यस्य जि इति जातं खलु ब्रह्मजियः इति वा किमपि अनिष्टं रूपं स्यात् तन्मा भवतु इत्येतदर्थं डा प्रत्ययः विहितः ब्रह्मज्यः कविदौ सर्वत्र संप्रसारणेभ्यो ड वाच्यः ब्रह्मजिनाति इति ब्रह्मज्यः सर्वत्र ग्रहणात् आतश्चोपसर्गे कः आह्वः सर्वत्र ग्रहणात् आतश्चोपसर्गे इति कः अपि न भवति आतश्चोपसर्गे इति एकं सूत्रमस्ति अस्माभिः पूर्वं दृष्टम् आतोनुपसर्गे कः इति अन्यत् आतश्चोपसर्गे इति अन्यत् आतश्चोपसर्गे इति सूत्रद्वयमस्ति उत्तरकृदन्तेपि पुनः एकं सूत्रम् आगच्छति एतद् अस्माभिः दृष्टम् आतश्चोपसर्गे उपसर्गे उपपदे आदन्ताद्धातोः कस्यात् खलु प्रह्वः ह्वे तन्तुसन्ताने इति धातुः वर्तते प्र इति उपसर्गपूर्वक ह्वे धातोः इदानीं आदेशोपदेशे शिति प्रह्वा आतश्चोपसर्गे इत्यनेन का आतोनुपसर्गे कः इति न भवति उपसर्गः उपपदे अस्ति कर्मण्यणपि न भवति अतः क प्रत्यये प्रह्वा क कविधौ इत्युक्ते एतद्वार्तिकं कुत्र पठितम् आतोनुपसर्गे कः इति सूत्रे पठितम् अतः तत्सूत्रविषयः एव स्यात् अस्य वार्तिकस्य तन्मा भवतु यः कोऽपि कप् प्रत्ययः अस्ति चेत् सम्प्रसारणयोग्यः कप् धातुः अस्ति चेत् तत्र क प्रत्ययः अन्येन सूत्रेण अन्यस्मिन् प्रकरणे अस्ति चेदपि तत्रापि ड एव भवतु इत्येतदर्थं सर्वत्र ग्रहणम् अत्र कृतं वार्तिके तेन किं भवति प्रह्वा ड डित्वसामर्थ्यात् अभस्यापि टेर्लोपः प्रह्वः अन्यथा अत्र प्रहुवः इति वा किमपि अनिष्टं रूपं स्यात् सम्प्रसारणे आतश्चोपसर्गे क प्रह्वा वकारस्य सम्प्रसारणम् उकारः प्रहु प्रहु प्रहुवः इति वा अनिष्टं किमपि रूपं स्यात् सर्वत्र ग्रहणात् आतश्चोपसर्गे आतोनुपसर्गे न आतश्चोपसर्गे इति कापवादोऽपि डः आह्वः प्रह्वः सुपिस्थः श्रोत्रारन्ति च निर्गुण्यैर्महर्षिभिर्हर्दिवं तोष्टूयमानोऽप्यगुणोद्भर्विजेतेतराम्